Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. श्रीमन्नारायणीयं दशकं 46 श्लोका 5 अयिते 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 सकलैः विनिश्चिते सकलैः विनिश्चिते सकलैर्विनिश्चिते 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 अयिते सकलैर्विनिश्चिते अयिते सकलैर्विनिश्चिते अयिते सकलैर्विनिश्चिते विमतिः चेत् विमतिः चेत् विमतिश्चेत् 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 वदनं विदार्यताम् वदनं विदार्यताम् वदनं विदार्यताम् विमतिश्चेत् वदनं विदार्यताम् विमतिश्चेत् वदनं विदार्यताम् विमतिश्चेत् वदनं विदार्यताम् अयिते सकलैर्विनिश्चिते विमतिश्चेत् वदनं विदार्यताम् अयिते सकलैर्विनिश्चिते विमतिश्चेत् वदनं विदार्यताम् अयिते सकलैर्विनिश्चिते विमतिश्चेत् वदनं विदार्यताम् इति मातृविभर्त्सितः इति मातृविभर्त्सितः इति मातृविभर्त्सितः मुखम् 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 इति मातृविभर्त्सितो मुखम् इति मातृविभर्त्सितो मुखम् इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् विकसत् पद्मनिभम् विकसत् पद्मनिभम् व्यदारयः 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 विकसत् पद्मनिभम् व्यदारयः विकसत् पद्मनिभम् व्यदारयः विकसत् पद्मनिभम् व्यदारयः इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम् इति मातृविभर्त्सितो मुखम् विकसत् पद्मनिभम् व्यदारयः अयिते सकलैर्विनिश्चिते विमतिश्चेद्वदनं विदार्यताम्
इति मातृविभक्सितो मुखम् विकसत् पद्मनिभं व्यदारयः।